अथ सुंदरकांडम रामाय शाश्वत सुविस्तृत षड्गुणाय सर्वेश्वराय बलवीर्य महार्णवाय नत्वा लिलंघयिषुरर्णवमुत्पपात निष्पीड्यतम गिरिवरम पवनस्य सूनुः चुक्षोभवारिधिरनुप्रययौ च शीघ्रम् यादो गणैः सह तदीयबलाभिकृष्टः वृक्षाश्च पर्वतगताः पवनेन पूर्वम् क्षिप्तोर्णवे गिरिरुदागमतस्य हेतोः श्यालोहरस्य गिरिपक्षविनाशकाले क्षिप्तोर्णवे समरुतोर्वरितात्मपक्षः हैमो गिरिः पवनजस्य तु विश्रमार्थम् उद्भिद्य वारिधिमवर्धदनेकसानुः नैवात्र विश्रमणमैच्छद विश्रमोऽसौ निःसीम पौरुषबलस्य कुतः श्रमोऽस्य आश्लिष्य पर्वतवरम् सददर्श गच्छन् देवैस्तु नागजननीम् प्रहिताम् वरेण जिज्ञासुभिर्निजबलम् तव भक्षमेतु यद्यत्वमिच्छसि तदित्यमरोदितायाः आस्यम् प्रविश्य सपदि प्रविनिःसृतोऽस्मात् देवानन्दयदुतः स्मृतमेषु रक्षन् दृष्ट्वा सुरप्रणयिताम् बलमस्य चोग्रम् देवाः प्रतुष्टुवुरमुम् सुमनोऽभिवृष्ट्या तैरादृतः पुनरसौ वियतैव गच्छन् छायाग्रहम् प्रतिददर्श च सिंहकाख्यम् लङ्कावनाय सकलस्य च निग्रहे स्याः सामर्थ्यमप्रतिहतम् प्रददौ विधाता छायामवाक्षिपदसौ पवनात्मजस्य सोऽस्याः शरीरमनुविश्य बिभेद चाशु निःसीममात्मबलमित्यनुदर्शयानो हत्वैव तामपि विधातृवराभिगुप्ताम् लम्बे सलम्बशिखरे निपपातलङ्का प्राकाररूपकगिरावथ सञ्चुकोच भूत्वा बिडालसमितो निशिताम् पुरीम् च प्राप्स्यन् ददर्श निजरूपवतीम् सलङ्काम् रुद्धो नयाश्वथ विजित्य च ताम् स्वमुष्टि पिष्टान्तयानुमत एव विवेश लङ्काम् मार्गमाणो बहिश्चान्तः सोऽशोकवनिकातले ददर्श शिंशुपा वृक्षमूलस्थितरमाकृतिम् नरलोकविडम्बस्य जानन् रामस्य हृद्गतम् तस्य चेष्टानुसारेण कृत्वा चेष्टाश्च संविदम् तादृक्चेष्टा समेताया अङ्गुलीयमदात्ततः सीताया यानि चैवासन्नाकृतेस्तानि सर्वशः भूषणानि द्विधा भूत्वा तान्येवासंस्तथैव च अथ चूडामणिम् दिव्यम् दातुम् रामाय सा ददौ यद्यप्येतन्न पश्यन्ते निशाचरगणास्तु ते द्युलोकचारिणः सर्वे पश्यन्त्रिशय एव च तेषाम् विडम्बनायैव दैत्यानाम् वञ्चनाय च पश्यताम् कलिमुख्यानाम् विडम्बोऽयम् कृतो भवेत् कृत्वा कार्यमिदम् सर्वम् विशङ्कः पवनात्मजः आत्माविष्करणे चित्तम् चक्रे मतिमताम् वरः अथ वनमखिलम् तद्रावणस्यावलुम्प्य क्षितिरुहमिममेकम् वर्जयित्वाशु वीरः रजनिचरविनाशम् काङ्क्षमाणोति वेलम् मुहुरतिरवनादितोरणम् चारुरोह अथाश्रुणोद्दशाननः कपीन्द्रचेष्टितम् परम्
दिदेश किंकरान् बहून् कपिर्निगृह्यतामिति। समस्तशो विमृत्यवो वराद्धरस्य किंकराः, समासदन्महाबलं सुरान्तरात्मनोऽङ्गजम्। अशीतिकोटियूथपं पुरःसराष्टकायुतम्, अनेकहेतिसङ्कुलं कपीन्द्रमावृणोद्बलम्। समावृतस्तथायुधैः सताडितश्च तैर्भृशम्, चकारतान् समस्तशस्तलप्रहारचूर्णितान्। पुनश्च मन्त्रिपुत्रकान् सरावणप्रचोदितान्, ममर्दसप्तपर्वतप्रभान्वराभिरक्षितान्। बलाग्रगामिनस्तथा सशर्ववाक्सुगर्वितान्, निहत्य सर्वरक्षसां तृतीयभागमक्षिणोत्। अनौपमं हरेर्बलं निशम्य राक्षसाधिपः, कुमारमक्षमात्मनः समं सुतं न्ययोजयत्। स सर्वलोकसाक्षिणः सुतं शरैर्ववर्षः, क्षितैर्वरास्त्रमन्त्रितैर्न चैनमभ्यचालयत्। समण्डमध्यगासुतं समीक्ष्य रावणोपमम्, तृतीय एष चांशको बलस्य हीत्यचिन्तयत्। निधार्य एव रावणः स राघवाय नान्यथा, यदीन्द्रजिन्मया हतो न चास्य शक्तिरीक्ष्यते। अतस्तयोः समो मया तृतीय एष हन्यते, विचार्य चैवमाशुतं पदोः प्रगृह्य पुप्लुवे। स चक्रवद्भ्रमातुरं विधाय रावणात्मजम्, अपोथयद्धरातले क्षणेन मारुते तनुः। विचूर्णिते धरातले निजे सुते स रावणः, निशम्य शोकतापितस्तदग्रजं समादिशत्। अथेन्द्रजिन्महाशरैर्वरास्त्रसम्प्रयोजितैः, ततक्षवानरोत्तमं न चाशकद्विचालने। अथास्त्रमुत्तमं विधेर्युयोज सर्वदुःसहम्, स तेन ताडितो हरिर्व्यचिन्तयन्निराकुलः। मया वरा विलङ्घिता ह्यनेकश स्वयम्भुवः, समाननीय एव मे ततोऽत्र मानयाम्यहम्। इमे च कुर्युरत्र किं प्रहृष्ट रक्षसां गणाः, इतीह लक्ष्यमेव मे स रावणश्च दृश्यते। इदं समीक्ष्य बद्धवत्स्थितं कपीन्द्रमाशुते, बबन्धुरन्यपाशकैर्जगाम चास्त्रमस्य तत्। अथ प्रगृह्यतं कपिं समीपमानयंश्च ते, निशाचरेश्वरस्य तं सपृष्टवांश्च रावणः। कपे कुतोऽसि कस्य वा, किमर्थमीदृशं कृतम्? इतीरितः स चावदत् प्रणम्य राममीश्वरम्। अवैहि दूतमागतं दुरन्तविक्रमस्य माम्, रघुत्तमस्य मारुतिं कुलक्षयेतवेश्वरम्। न चेत् प्रदास्यसि त्वरन् रघुत्तमप्रियां तदा, सपुत्रमित्रबान्धवो विनाशमाशु यास्यसि। न रामबाणधारणे क्षमाः सुरेश्वरा अपि, विरिञ्च शर्वपूर्वकाः किमु त्वमल्पसारकः। प्रकोपितस्य तस्य कः पुरःस्थितौ क्षमो भवेत्? सुरासुरोरगादिके जगत्यचिन्त्यकर्मणः। इतीरिते वधोद्यतं न्यवारयद्विभीषणः, स पुच्छदाः कर्मणि न्ययोजयन्निशाचरान्। अथास्य वस्त्रसञ्चयैः पिधाय पुच्छमग्नये, ददुर्ददाहनास्य तन्मरुत्सखो हुताशनः।
ममर्ष सर्वचेष्टितं सरक्षसां निरामयः बलोद्धतश्च कौतुकात् प्रदग्धुमेव तां पुरीं ददाह चाखिलां पुरीं स्वपुच्छगेन वह्निना कृतिस्तु विश्वकर्मणोऽप्यदह्यतास्य तेजसा सुवर्णरत्नकारितां स राक्षसोत्तमैः सह प्रदह्य सर्वतः पुरीं मुदान्वितो जगर्ज च स रावणं सपुत्रकं तृणोपमं विधाय च तयोः प्रपश्यतोः पुरीं विधाय भस्मसाद्ययौ विलङ्घ्य चार्णवं पुनः स्वजातिभिः प्रपूजितः प्रभक्ष्य वानरेशितुर्मधुप्रभुं समेयिवान् रामं सुरेश्वरमगण्यगुणाभिरामं सम्प्राप्य सर्वकपिवीरवरैः समेतः चूडामणिं पवनजः पदयोर्निधाय सर्वाङ्गकैः प्रणतिमस्य चकार भक्त्या रामोऽपि नान्यदनुदातुममुष्य योग्यम् अत्यन्तभक्तिभरितस्य विलक्ष्य किञ्चित् स्वात्मप्रदानमधिकं पवनात्मजस्य कुर्वन् समाश्लिषदमुं परमाभितुष्टः इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये सप्तमोऽध्यायः। अथ सुंदरकांडम रामाय शाश्व